এয়া চাওঁগৈ ঘৰ। तिमीले हेर्छौ मोबाइल? बाटामा झरेछ म। छैन, मेरो आमाको छैन हुनुहुन्थ्यो कि भनेर भने। यस्तो पानी आयो भने पानी मिलाएर। है। होइन। के भएर सबै कुरो गरेको हेर्दै गऱ्यो भने जान्थेँ। हो त नि। यो चाहिँ अस्ति। हल्लाएर बस्ने म चाहिँ। यहाँ छैन। चल्दा त लौरिन्छ त, सानो खाले छ भने सानो खाले। बाँसको लौरोमा हो कि? होइन क्या, टिचरले कहाँ भेटेर खाएर बोलाउँछ यो होइन। रुमाल बिहान पाए सजिलो। तरकारी त आलु उसिन्नको छैन होला। पानीले यस्तो भिजेको बनायो, अझसम्म जग्गी बनाउनु सुर्सारै छैन। के पो चुलो? यिनीहरू भर्खर उठे। ल्याउनु त। तपाईँ तपाईँ मलाई हेरिदिने तपाईँ। आइसक्यो यहाँ, मैले पलाएको सबै खाएँ होला। ल। तर बेसी हुन्न, हुन्छ। नानी सानो। ओइ, हाई हाई। खै कालो रेखी भाइ त। शिवजीलाई बनाउनु, त्यसमा चाहिँ यसलाई बनाउनु ल। ठिक छ बुवा। 25 वटा ल्यायो। यता। ल, अलि बनाउनु। म जान्छु, म अन्टीलाई लिएर आउँछु। अस्ति सुनेको थिएँ त नि, आज हुँदैन। हिजो 16 गते हो। आज भित्रै भ्याएँ। बुझिनँ। त्यहाँ दुईटा गोदान गराएर एउटा उहाँलाई दियो। छार्दिनु पर्छ। पानी सोसिन्छ। म त अहिले अनलाइन हेरेको 8 घन्टा अगाडि रहेछ। पैसा त मैले हिजो हाल्छु। लिएर आएर यहाँ राख्यो। तपाईँ हजुरले त आउनु आरी त्यतै अगाडि दिनु। भगवते वासुदेवाय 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 ॐ नमो भगवते वासुदेवाय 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 ॐ नमो भगवते वासुदेवाय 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 ॐ नमो भगवते। अब त रातो लाउने हो मान्छे। ॐ नमो भगवते वासुदेवाय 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 ॐ नमो भगवते वासु। यता चढाइदिनु ल। अब सबैले त्यहाँ अब मध्याह्नको फलारी के छ? मन्त्रार्थ सफला सन्तु प्रणा सन्तु मनोरथा शत्रुणां मतिना सस्तु मित्राणां दयास्तव श्रीवत्सस्य सर्वजात्पमानं मह्यते धनं धान्यं पशुं पवित्रलाभं बौधं लाभं भवति लाभं शतसंवत्सरं दीर्घमायुः। भयो लिएर जानु, उतार चढाइदिनु पर्ने। तपाईँले यतापट्टि बस्नु, हजुर यहाँ बसेर टिको लगाइदिनु त सजिलो हुन्छ। अब सुरुमा मध्याह्न गरेर श्रीवर्चस्यमानयते धनं धान्यं पशुं लाभं बहुधन लाभं भो भक्ति लाभं शतसंवत्सरं दीर्घमायो लहु टिको लगाउनु। तिमीहरू नि टिको मात्र लगाइदिनु, ती बटुकलाई भोलि बाँधिदिने हो। बटुक यता त होइन, बटुक त यता दाइ हो हाँसेर उहाँले लगाइदिनु। कति केरा खाएर यसले त बिरामी हुनलाई। होइन प्लास्टिकमा राख्नु। छोरीहरूलाई बाँधिदिएर हामीले पनि। ए दिदी, ए दिदी नभए हुँदैन। त्यहाँदेखि काटेर गरे नि भइहाल्यो नि। एउटा दुईटा तिनटा ठ्याक्कै पुग्ने भयो, ठ्याक्कै पुग्ने भयो। हुनु पर्यो नि, बाँधेको छैन यहाँ बनाउँदै बनाएन। लु दिन त यता सुपारी दिन त। अस्माकमे मृत्तिकास्तमे गिरयस्तमे पर्वतास्तमे सकतास्तमे वनस्पतयस्तमे हिरण्यन्तमे स्तमे श्यामन्तमे लोहन्तमे शीतन्तमे तमुतमे दीर्घगन्ताम अग्निसम आपसमे दीर्घसम ओघनासमे ऋतुपचासमे कृष्णपचासमे ब्राह्म्यास्तमे पशव आरण्यास्तमे वित्तन्तमे वित्तिसमे भूतन्तमे भूतिसमे दिदीनकल्पन्ताम वसुतमे वसतिसमे कर्मचमे सतिसम अर्थसम एमचम इत्यासमे गतिसमे जगेन कल्पन्ताम अग्निसम इन्द्रश्च। नमः पार्वतीपते हर हर महादेव। ध्वजपताकाय नमः गन्धकालपुष्पाणि समर्पयामि। ल त्यहाँ भ्याएता दक्षिणको बाटो पश्चिमको ढोका हुन्छ, ढोकाका दुईपट्टि मात्रै है। अहिले 10 दिक्पालको फेरि घुमेर आउँछ। पश्चिम द्वारे तँलाई पढ्न पठाएको त पढिनस् होइन? हजुर। यहाँ बसेर पढ। के मलाई यहाँ जब गर्ने नमो भगवती वासु। म त सहयोगमा त गएको थिएँ पाठ गर्न, अरू नै दिएँ। यहाँ चाहिँ यस्तो हुँदैन होला पक्कै। यदि स्थापना भइसक्यो त्यो उठाउन मिल्दैन, यो उठाउन मिल्दैन, विचार गर्नु परेन आफै। अब यो उठाउन मिल्दैन। कपडा फेर्न, यो कपडा फेर्न मैले जान्दिनँ नि म, किनकि मल्लु निस्किँदा यहाँ अघि नै हाली पकाएर खिचिनन् क्या, खिचिसक्यो। दर्शयामि। एउटा रोटी राखिदिनु त्यहाँ टपरी आफै राख्ने, मैले त्यो लिएर यस्तो यहाँ राखिदिने, छेउमा राख्ने, माथि छुने तल राखिदिने। ल अब फुल लिएर थोरै थोरै फुल लिनु सबैले। थोरै थोरै फुल लिएर हात जोड्ने है। भूषणन्ताय सहस्राय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, महालक्ष्याय नमः, नारसिंहाय नमः, ओम अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, कृष्णाय नमः, प्रणवाय नमः। फेरि अङ्ग प्रत्यङ्गको पूजा हुन्छ। पहिला पाउदेखि पूजा गर्ने दामोदराय नमः, पादं पूजयामि, माधवाय नमः, जानुं पूजयामि, पद्मनाभाय नमः, नाभिं पूजयामि, विश्वमूर्तये नमः, उरुं पूजयामि, ज्ञानगम्याय नमः, हृदयं पूजयामि, श्रीकण्ठाय नमः, कण्ठं पूजयामि, सहस्रभैरवे नमः, बाहुं पूजयामि, गोविन्दाय नमः, नेत्रे पूजयामि, गुरुभाय नमः, ललाटं पूजयामि, ॐ नासिश्रेष्ठाय नमः, नासिकां पूजयामि, ॐ सर्वेशाय नमः, श्रुतं पूजयामि, सर्वकर्मप्रदाय नमः, शिखां पूजयामि, सहस्रशीर्षे नमः, शिखां पूजयामि। ओम शारदा स्वरूपिणे नमः। लक्ष्मी नारायण स्वरूप सर्वांगं प्रसादयामि। लक्ष्मी सहित श्री नारायण नमः। कर्पूर पनि राखिएको छैन, त्यहाँ राखिएको छ। ल थोरै जल घुमाइदिनु। जय दुर्गे जय दुर्गे जय दुर्गे जय दुर्गे दुर्गा तुम्हारी जय दुर्गे जय दुर्गे जय दुर्गे दुर्गा तुम्हारी जय दुर्गे जय दुर्गे जय दुर्गे दुर्गा तुम्हारी जय दुर्गा दुर्गा भवानी की जय। नमः शिवाय नमः शिवाय ओम नमो भगवते नमः शिवाय नमः शिवाय नमः शिवाय ओम नमो। जग्नु त भयो। ओम नमो भगवते वासुदेवाय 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 ओम नमो भगवते वासुदेवाय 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 ओम नमो भगवते वासुदेवाय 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 ओम नमो भगवते वासुदेवाय वासुदेव भगवान नारायण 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 श्रीमन नारायण। नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण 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 श्रीमन्नारायण नारायण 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 लक्ष्मी नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण कोटि नमस्कार देवता पितृ साधनाय देवता पितृ साधनाय कोटि नमस्कार देवता पितृ साधनाय कोटि नमस्कार कोटि नमस्कार कोटि नमस्कार देवता पितृ। ढङ्गिनी साँडे साँडे भइछ यो त बडी बडी नानीलाई बडी रोइसक्यो। हेर्न फेरि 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 दादालाई किन पिटिङ? नानीलाई।